ಅಖಂಡ ಮಂಡಲಾಕಾರಂ ವ್ಯಾಪ್ತಮ್ ಎನ ಚರಾಚರಂ ತಪ್ಪದಂ ದರ್ಷಿತಮ್ तस्मै श्री गुरवे नमः श्रीरामकृष्णः राखालः इदानीं बृन्दावने बलरामेण साकमेव अस्ति अहो बलरामस्य कीदृशः उत्तमस्वभावः केवलं मम कृते सः ओडिश्शां न गच्छति तत्र तस्य भूमिः अस्ति तस्य भ्राता ततः मासाशनम् अप्रेषयित्वा तस्मै पत्रं लिखितवान् आसीत् त्वम् अत्रैव आगच्छ कल्कत्तायां त्वया किमर्थं वृथा धनस्य व्ययः करणीयः इति किन्तु मम सहवासार्थं सः तथा न कृतवान् भगवति तस्य कियती प्रीतिः दिवानिशं भगवत्सेवायामेव सः निरतः भवति ते युवकाः इतोपि कामकाञ्चनाभ्यां स्पृष्टाः न सन्ति ते नित्यसिद्धाः इति अहं ज्ञातवानस्मि अतः अहं तान् भृशम् इच्छामि अत्र नरेन्द्रः प्रथमवारं यदा आगतवान् आसीत् तदा तेन धृतानि वस्त्राणि मलिनानि आसन् किन्तु तस्य आन्तर्ये कोपि विशेषः अस्ति इति तस्य नेत्रे मुखं च दृष्टवतः मम अभासत सः अत्र यदा आगतवान् तदा प्रकोष्ठे अन्ये बहवः आसन् चेदपि केवलं तेन सह एव वदामि स्म तदा सः मां कृपया तैः सह अपि वदतु इति वदति स्म अनन्तरम् अहं

भोलानाथः अवदत् महाशय कस्यापि कायस्थ युवकस्य कृते भवान् एवं वर्तते यत् तत् समीचीनं न सः केवलम् एकः साधारणः विद्यावान् तस्य कृते भवान् किमर्थम् एतावत् उत्कण्ठते इति सतिपती इव भवनाथ नरेन्द्रौ अत्यन्तम् अन्योन्यौ अतः नरेन्द्रस्य गृहस्य समीपे एकं प्रकोष्ठं भाटकार्थं स्वीकर्तुम् अहं भवनाथम् अवदम् तौ द्वौ अपि निराकारभगवति आसक्तौ स्त्रीभिस्साकम् अधिकः समयः न यापनीयः तदा तदा गत्वा ताः न मेलनीयाः इति अहं युवकेभ्यः पूर्वप्रबोधनं यच्छन्नस्मि हरिपदः घोषपारस्य कस्याश्चित् महिलायाः जाले पतितवान् अस्ति सा वात्सल्यभावं प्रदर्शयन्ती अस्ति हरिपदः इतोपि लघुबालकः सः किमपि न जानाति तत्सम्प्रदायस्य स्त्रियः युवकैः साकं तथा वर्तन्ते हरिपदः तस्याः अङ्के संविशति सा स्वहस्तेन तस्मै आहारं प्राशयति इति मया श्रुतं तथा क्रियते यत् तत् उत्तमं न इति हरिपदम् अहं वक्तुमस्मि अन्ते तया प्रदर्श्यमानः वात्सल्यभावः अन्यरीत्या परिणमते तत्सम्प्रदायस्य स्त्रियः पुरुषैः साकं साधनं कुर्वन्ति ताः पुरुषं कृष्णरूपेण पश्यन्ति तं राघकृष्णः इति व्यपदिशन्ति तत्सम्प्रदायस्य गुरुः स्त्रियं पृच्छति त्वया रागकृष्णः लब्धः वा इति सा वदति आम् लब्धः अस्ति इति तद्दिने सा स्त्री अत्र आगता आसीत् तस्याः वीक्षणरीतिः समीचीना इति न अभात् अहं तामवदम् अवश्यं चेत् त्वं हरिपदेन सह इदानीं यथा वर्तसे तथा वर्तस्व किन्तु तस्य विषये कदापि दुष्टां भावनां मास्थापय इति साधनावस्थायां विद्यमानान् युवकान् स्त्री यद्यपि भक्ता अस्ति तथापि तस्याः समीपे उपविश्य सल्लापं मा कुरुत अवश्यं चेत् स्थित्वा द्वित्रिवचनानि उक्त्वा ताः प्रेषयत इति वदामि सिद्धपुरुषाः अपि स्वरक्षणार्थं लोकशिक्षणार्थं च साकं सल्लापं न कुर्युः स्त्रियः यदा मां द्रष्टुम् आगच्छन्ति तदा अहमपि किञ्चित् कालानन्तरं ताः वदामि गत्वा देवदर्शनं कृत्वा आगच्छन्तु इति तथापि ताः उत्थाय न गच्छन्ति चेत् आहमेव उत्थाय प्रकोष्ठात् बहिः गच्छामि मृष्वा दृष्ट्वा अन्ये अपि से